नमो नमः। आचार्य द्वितीय वर्षे अधीयानाः ये छात्राः वर्तन्ते तेषां समेषां समक्षं वाक्यपदीयस्य ब्रह्मकाण्डस्य व्याकरणस्य प्राधान्य बोधिकां कारिकाम् आश्रित्य पाठं पाठयितुम् अद्य अहं समुपस्थितः। इतः पूर्वं गतकक्षायाम् आसन्नं ब्रह्मणस्तस्य तपसामुत्तमं तपः सप्तब्रह्मणः अत्यन्तं समीपं तथा च तपसामुत्तमं तपः छन्दसां प्रथमम् अंगं व्याकरणं वर्तते इति भवन्तः अधीतवन्तः। तेन व्याकरणस्य रक्षारूपं प्रयोजनम् अथ च ऊहरूपं प्रयोजनम् अथ च अथ च आगमरूपं प्रयोजनं प्रतिपादितं। ततः परं प्राप्तरूपविभागायाः यो वाचः परमो रसः यत्तत्पूर्णतमं ज्योतिः तस्य मार्गोऽयमाञ्जसः। प्राप्तरूपविभागायाः रूप वर्ण विभाग युक्ता पद विभाग युक्ता वाक्य विभाग युक्ता या वैखरी वाक् वर्तते तस्याः वाचः साधुत्वज्ञानाय व्याकरण रूपः यः उपायः वर्तते सः आञ्जसः उपायः सरलः उपायः लाघव मूलकः उपायः। अनेन लाघव रूपं प्रयोजनं भवद्भिः गतकक्षायाम् अधीतं। व्याकरणस्य रक्षारूपं प्रयोजनम् अथ च ऊहरूपं प्रयोजनम् अथ च आगमरूपं प्रयोजनम् अथ च लाघवरूपं प्रयोजनं गतकक्षायां भवन्तः अधीतवन्तः। अद्य व्याकरणस्य प्राधान्यं यत् प्रतिपादितं गतकक्षायां पुनश्च तत् प्राधान्यम् एव प्रतिपादयितुम् अग्रिमं श्लोकं लिखति भर्तृहरिः। किं लिखति? अर्थप्रवृत्तितत्त्वानां शब्दा एव निबन्धनम् तत्त्वावबोधः शब्दानां नास्ति व्याकरणाधृते। अर्थप्रवृत्तितत्त्वानां निबन्धनं शब्दा एव शब्दानां तत्त्वावबोधः व्याकरणाधृते नास्ति इति अन्वयः। अन्वयः कः वर्तते? तर्हि अर्थप्रवृत्तितत्त्वानां निबन्धनं शब्दा एव शब्दानां तत्त्वावबोधः व्याकरणाधृते नास्ति इति श्लोकस्य अन्वयः। तर्हि अर्थप्रवृत्तितत्त्वानां शब्दा एव निबन्धनं शब्दा एव निबन्धनम् अर्थात् मूलं कारणं शब्दा एव वर्तते। अर्थानां प्रवृत्तौ निमित्तम् अर्थप्रवृत्तितत्त्व अर्थानां प्रवृत्तौ यत्तत्त्वं तेषां तत्त्वानां निबन्धनं व्याकरणं शब्दा एव वर्तते। तदेव लिखितं। अर्थप्रवृत्तितत्त्वानां शब्दा एव निबन्धनम् अत्र समासः एवं कर्तव्यः। अर्थानां प्रवृत्तौ अर्थानां प्रवृत्तिः अर्थप्रवृत्तिः अर्थप्रवृत्तेः तत्त्वानि
इति अर्थ प्रवृत्ति तत्वानि तेषाम् अर्थ प्रवृत्ति तत्वानां निबंधनम कारणम शब्दा एव। तर्हि अर्थानाम् अर्थपदेन कस्य ग्रहणं त गवादीनां व्यक्तेः ग्रहणं, गवादि व्यक्तेः ग्रहणं। तर्हि गवादि रूपा जे अर्थाः तेषाम् अर्थानां प्रवृत्तौ, प्रवृत्ति कथं भवति गवादौ, गवादौ प्रवृत्तिः, प्रवृत्ति अर्थात प्रवर्तना, प्रवर्तना प्रवृत्ति। तक आनयनादि रूपम बंधनादि रूपम या प्रवृत्ति आनयने प्रवृत्ति भवति। अर्थानां गवादि व्यक्तीनां प्रवृत्ति अर्थात आनयने प्रवृत्ति बंधनादौ प्रवृत्ति। गामानय इति उच्चारिते सति आनयने प्रवृत्ति, बधान इति उच्चारिते सति बंधने प्रवृत्ति। तर्हि अत्र प्रवृत्तिपदेन आनयन बंधनादि रूपा प्रवृत्ति गृह्यते, स्वीक्रियते। तर्हि अर्थानां प्रवृत्तेः तत्वानि, अर्थानां प्रवृत्तौ प्रवृत्तेः तत्वानि, तत्वानि अर्थात सामान्य ज धर्मः, सामान्य भूतः ज धर्मः, गोत्वादि, गोत्व अस्वादि रूपः च धर्मः। गोप व्यक्तौ अस्वत्व रूपः धर्मः तिष्ठति, अस्वत्व सामान्यं तिष्ठति। गो व्यक्तौ गोत्व सामान्यम, अश्व व्यक्तौ अस्वत्व सामान्यम। तर्हि गोत्व सामान्य रूपः च अर्थः अस्वत्व सामान्य भूत अर्थ एव तत्वपदेन उच्यते। तर्हि अर्थ प्रवृत्तौ तत्वं, तर्हि गोत्व अस्वत्वादीनि तत्वानि सन्ति, गोत्व अस्वत्वादीनि तत्वानि सन्ति। और तेषां तत्वानां अर्थ प्रवृत्ति तत्वानां, अर्थ प्रवृत्ति तत्वानां अर्थात गोत्व अस्वत्व रूप तत्वानां निबंधनं कारणं शब्दा एव वर्तन्ते, शब्दा एव सन्ति। तर्हि अर्थ प्रवृत्ति तत्वानां शब्दा एव, ततो हि शब्देनैव प्रवृत्ति अर्थ प्रवृत्ति तत्वे अर्थ प्रवृत्ति तत्वानां निबंधनं मूलं कारणं किमस्ति, शब्दा एव सन्ति, शब्दा एव वर्तन्ते। तदेव उच्यते अर्थ प्रवृत्ति तत्वानां शब्दा एव निबंधनं। शब्दानां तत्वावबोध, शब्दानां अथ जे शब्दाः सन्ति अर्थ प्रवृत्ति तत्वानां जे शब्द निबंधनं शब्दाः, मूलं जे शब्दाः, तेषां शब्दानां तत्वावबोधः, यथार्थबोधः, यथार्थस्वरूपबोधः नास्ति व्याकरणादृते। तो व्याकरणादृते भवितुं न शक्नोति। व्याकरणादृते इत्यत्र अन्यारादितरर्थे दिक्शब्दाच्युत्तरपदाजाहि युक्ते इत्सूत्रेण ऋते योगे पंचमी व्यक्ति। व्याकरणं विना नास्ति। व्याकरणेनैव शब्दानां तत्वावबोधः भवितुमर्हति, यथार्थबोधः भवितुमर्हति। व्याकरणेनैव शब्दानां तत्वावबोधः भवितुमर्हति। केनचित् मीमांसकेन उक्तमासीत् तत्वावबोधः शब्दानां नास्ति श्रोत्रेन्द्रियादृते। श्रोत्रेन्द्रियं विना शब्दानां तत्वावबोधः भवितुं न शक्यते। तत् खण्डयितुमेव अत्र भर्तृहरिणा लिखितं। तत्वावबोधः शब्दानां नास्ति
श्रोत्रेन्द्रियादृते इति खण्डयितुं लिखितं तत्त्वावबोध शब्दानां नास्ति व्याकरणादृते। व्याकरणं विना शब्दानां शब्दानां बोधः यथार्थबोधः भवितुं न शक्यते। अयं भावः शब्दस्य द्वे रूपे स्तः। शब्दस्य द्वे रूपे स्तः। केच ते द्वे रूपे तर्हि एकं साधुत्वम् अपरश्च शब्दस्वरूपम्। तर्हि शब्दस्वरूपस्य ग्रहणं श्रोत्रेन्द्रियेण स्यात् भवेन्नाम तस्य ग्रहणं शब्दस्य ग्रहणं श्रोत्रेन्द्रियेण। किन्तु साधुत्वरूपं यद् वर्तते, साधुत्वं यद् वर्तते तस्य साधुत्वस्य ज्ञानं व्याकरणेनैव भवति। यतो हि व्याकरणं प्रतिपादयति इयं प्रकृतिः, अयं प्रत्ययः, अयं प्रकृत्यर्थः, अयं प्रत्ययार्थः, अयं विशिष्टार्थः इत्यनेन प्रकारेण व्याकरणेन साधुत्वं प्रतिपाद्यते। अस्मिन् अर्थे अयं सक्तः। स्वामिनि अर्थे अयं सक्तः। स्वामिनि अर्थे, वैश्ये अर्थे अर्यः शब्दः साधु। तर्हि व्याकरणेन किं प्रतिपाद्यते? साधुत्वं प्रतिपाद्यते। अस्मिन् अर्थे अयं शब्दः साधु इति व्याकरणेन प्रतिपाद्यते। निरुक्तेन किं प्रतिपाद्यते? निरुक्तेन प्रतिपाद्यते अस्य शब्दस्य अयम् अर्थः साधु। अस्य शब्दस्य अयम् अर्थः साधु इति निरुक्तेन प्रतिपाद्यते। और अस्मिन् अर्थे अयं शब्दः साधु इति व्याकरणेन प्रतिपाद्यते। इति निरुक्त व्याकरणयोर्मध्ये अस्ति कश्चन भेदः। अतः निरुक्तेनैव सम्भवति व्याकरणस्य का आवश्यकता इति वक्तुं न शक्यते। व्याकरणेन अस्मिन् अर्थे अयं शब्दः साधु, शब्दानां साधुत्वं प्रतिपाद्यते। और निरुक्तेन अर्थस्य साधुत्वं प्रतिपाद्यते। अस्य शब्दस्य अयम् अर्थः साधु। तर्हि अर्थस्य साधुत्वं निरुक्तेन, शब्दानां अर्थानां साधुत्वं निरुक्तेन और शब्दानां साधुत्वं व्याकरणेन। इति अस्ति व्याकरण निरुक्तयोर्मध्ये भेदः। अतः व्याकरणस्यापि आवश्यकता वर्तते। व्याकरणस्य आवश्यकता वर्तते शब्दानां साधुत्व प्रतिपादनाय। तर्हि साधुत्वमेव, साधुत्वं किं रूपं? पूर्णजनकतावच्छेदक धर्म विशेष रूपं साधुत्वं। पूर्णजनकतावच्छेदक धर्म विशेषं साधुत्वं, पापजनकतावच्छेदक धर्म विशेषः असाधुत्वं। तर्हि साधुत्वेन साधु शब्देनैव अर्थो विधेयः, नापशब्देन। यतो हि समानायाम् अर्थावगतौ शब्देन चापशब्देन धर्मनियमः क्रियते। तर्हि धर्मनियमं प्रतिपादयितुम् अर्थात् शब्दानां साधुत्वज्ञानं व्याकरणं विना भवितुं न शक्यते। तत्त्वावबोधः अर्थात् साधुत्वज्ञानं। शब्दानां तत्त्वावबोधः, शब्दानां साधुत्वज्ञानम्, अवबोधः ज्ञानं, तत्त्वं साधुत्वं, तत्त्वानाम् अवबोधः, साधुत्वानां तत्त्वस्य अवबोधः, साधुत्वस्य अवबोधः, तत्त्वावबोधः, साधुत्वस्य ज्ञानं। व्याकरणादृते व्याकरणं विना भवितुं न शक्यते। व्याकरणं विना नास्ति इति भावः इति कारिकायाः अर्थः। पुनश्च प्राधान्यं प्रतिपाद्यते। अग्रिमेन श्लोकेन किं प्रतिपादयति भर्तृहरिः कि तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानाम् अधिविद्यं प्रकाशते। तद्वारम् अपवर्गस्य स्वर्गस्य, अपवर्गस्य अर्थात मोक्ष रूप स्वर्गस्य अथवा
अपवर्गस्य द्वारं व्याकरणमस्ति। तद अर्थात तद व्याकरणं तत् शब्दः बुद्धिस्थ परामर्शकः वर्तते, सर्वनाम शब्दः वर्तते। सर्वनाम शब्दः बुद्धिस्थ परामर्शकः। बुद्धौ किमस्ति? व्याकरणं। तत्त्वावबोध शब्दानां नास्ति व्याकरणादृत्ये व्याकरणम् आगतं। तं व्याकरणमेव अवधारयति तच्छब्दः। तद् व्याकरणम् अपवर्गस्य द्वारं वाङ्मलानां चिकित्सितं सर्वविद्यानां पवित्रम् अधिविद्यं प्रकाशते इत्यन्वयः इति श्लोकस्य अन्वयः। तद् व्याकरणम् अपवर्गस्य अज्ञानबन्ध दुःखान् मोक्षस्य ब्रह्म साक्षात्कार रूपं द्वारम् अस्ति। व्याकरणं मोक्षस्य द्वारं वर्तते। कथं मोक्षस्य द्वारः? प्रमाणं किमस्ति? तर्हि महाभाष्यकारः अस्माकं प्रमाणभूतः। महाभाष्यकारः वदति, किं वदति? महता देवेन न साम्यं यथा स्यात् इत्यध्येयं व्याकरणं। महान् देवः शब्दवृषभः शब्दब्रह्मणा तेन शब्दब्रह्मणा अस्माकं सायुज्यं स्यात् इति अध्येयं व्याकरणं। तर्हि महता देवेन न साम्यं यथा स्यात् साम्यं सायुज्यं स्यात् इत्यध्येयं व्याकरणम् इति पतञ्जलिः प्रमाणमस्ति यत् व्याकरणेन मोक्षः प्राप्यते। तत्र सन्देहः जागर्ति कि व्याकरणेन शब्द साक्षात्कारो भवति, आत्मसाक्षात्कारेण मोक्षप्राप्ति, न तु शब्द साक्षात्कारेण। तर्हि व्याकरणेन शब्दस्य साक्षात्कारः भवति। तन्निराकरणाय लिखति भर्तृहरिः, अभिप्रयोक्तुरात्मानं शब्दमन्तरवस्थितं प्राहुर्महान्तं ऋषभं येन सायुज्यमिष्यते। अंतरा ज्ञाता च वर्तते तेन सप्तवृषभः तेन सप्तवृषभेण अस्माकं सायुज्यं यथा स्यात् इति अध्येयं व्याकरणम् इति भर्तृहरिः लिखति अस्मिन् ब्रह्मकाण्डे एव। तथा च लिखति अत्रातीत विपर्यासः केवलामनुपश्यति छन्दस्य छन्दसां योनिम् छन्दोमयीं तनुं पश्यति। आत्मा छन्दोमयीं तनुं पश्यति। तनुम् अर्थात् ब्रह्मणः तनुं शरीरं पश्यति। आत्मा ब्रह्मणः तनुं शरीरं पश्यति। तेन शब्द साक्षात्कारः, तेन शब्द साक्षात्कारेण मोक्षः भवति। स्पष्टतया एवं अवगन्तव्यं तयोः द्वयोः श्लोकयोः अयं भावः, इदं तात्पर्यं यत् अस्माकं यः शब्दः वर्तते, अस्माकं वैयाकरणानां यः शब्दः वर्तते, स च शब्दः ब्रह्मरूपः स्फोटात्मकः शब्दः वर्तते। स्फोटात्मकः च शब्दः ब्रह्मरूपः स्फोटात्मकः च शब्दः, स च शब्दः आत्मरूपः ज्ञानरूपः वर्तते। रूपात्मा वर्तते, आत्मरूपज्ञानं वर्तते। तर्हि आत्मरूपज्ञानस्य साक्षात्कारः आत्मज्ञानरूपशब्दस्य साक्षात्कारः व्याकरणेन भवति। तर्हि व्याकरणेन आत्मज्ञानरूपः यः शब्दः स्फोटात्मकः शब्दः वर्तते, हृदये से विराजमानः स्फोटात्मकः शब्दः वर्तते, स आत्मज्ञानरूपः। तर्हि ज्ञानरूपस्य शब्दस्य साक्षात्कारेण किं भवति? शब्दस्य साक्षात्कारेण मोक्षः भवति। तर्हि व्याकरणेन
तादृशस्य शब्दस्य साक्षात्कारो जायते अस्मात् कारणात् व्याकरणेन मोक्षः भवति। तदेव उच्यते तद्द्वारम् अपवर्गस्य तद्व्याकरणम् अपवर्गस्य द्वारं वाङ्मलानां चिकित्सितं वाचामलं वाङ्मलं तेषां मलानां वाङ्मलानां वाचोमलानाम् अपभ्रंशरूपाणां दोषाणां चिकित्सितम् अर्थात अपनयन साधनम दूरीकरण साधनम अपभ्रंशरूपः जः दोषः वर्तते तस्य दोषस्य अपनयन साधनम किमस्ति व्याकरणम अपभ्रंश दोषस्य दोषः वाङ्मलः वर्तते तदोषाः वाङ्मलाः वर्तन्ते वाङ्मलानां चिकित्सितम् अपनयन साधनं व्याकरणमस्ति वाङ्मलानां चिकित्सितम् अपनयन साधनम् अयं भावः आयुर्वेदेन प्रकारेण आयुर्वेदशास्त्रं शारीरदोषाणां वातपित्तकफानां तत्प्रभावाणां च ज्वरादिरोगाणाम् अपनयनं करोति आयुर्वेदशास्त्रं ज्वरादिरोगाणां वातपित्तकफानां तत्प्रभावाणां ज्वरादिदोषाणाम् अपनयन साधनं येन प्रकारेण आयुर्वेदशास्त्रं वर्तते तेनैव प्रकारेण व्याकरणशास्त्रम् अपभ्रंशरूप दोषाणां मलानाम् अपनयन साधनं व्याकरणमस्ति इति वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानां पवित्रं वर्तते। कथं सर्वविद्यानाम् इत्यत्र जतस्थ निर्धारणम् इत्यनेन षष्ठी विभक्ति वर्तते अर्थात सर्वविद्यासु वा पवित्रं व्याकरणं वर्तते। सर्वविद्यासु वा पवित्रं किं सर्वविद्यानां पवित्रं व्याकरणं तदेव उच्यते पवित्रं सर्वविद्यानां। कथं पवित्रं सर्वविद्यानाम् अस्मात् कारणात् पवित्रं सर्वविद्यानां यतो हि इदं व्याकरणम् अनेन व्याकरणेन साधुत्वज्ञानं प्रतिपाद्यते। साधुत्वम् अर्थात पूर्णजनकतावच्छेदक धर्म विशेष रूप साधुत्वं प्रतिपाद्यते। अस्मात् कारणात् सर्वविद्यानां पवित्रं पवित्रं सर्वविद्यानां तद्व्याकरणमेव। अधिविद्यं प्रकाशते अधिविद्यं सर्वासु विद्यासु इति अधिविद्यम् इत्यत्र विभक्त्यर्थे अव्ययीभाव समासः अव्ययं विभक्ति इत्यादिना अधिविद्यं प्रकाशते सर्वासु विद्यासु तद्व्याकरणं प्रकाशते तद्व्याकरणमेव प्रकाशितं भवति। कथं सर्वासु विद्यासु प्रकाशितं यतो हि सर्वासु विद्यासु शब्दाः वर्तन्ते तेषां समेषां शब्दानाम् अर्थाः वर्तन्ते तर्हि अर्थे अयं शब्दः साधु इति साधुत्व प्रतिपादनद्वारा यदि अयम् अस्मिन् अर्थे अयं शब्दः साधु इति व्याकरणेन प्रतिपाद्यते मया पूर्वमुक्तमेव अस्मिन् अर्थे अयं शब्दः साधु तर्हि शब्देन साधु शब्देनैव अर्थो विधेयः इति यदा आगमिष्यति तर्हि साधु शब्देनैव अर्थो विधेयः सर्वासु विद्यासु व्याकरणेन प्रतिपादितं यत्साधुत्वं तत्साधुत्वम् एव वर्तते। अस्मात् कारणात् अर्थात साधवः शब्दाः एव तत्र निहिताः वर्तन्ते सर्वासु विद्यासु नामभ्रंशाः शब्दाः वर्तन्ते। के शब्दाः सन्ति साधवः शब्दाः सन्ति संस्कृताः शब्दाः सन्ति संस्कृताः शब्दाः अर्थात् साधवः शब्दाः अर्थात् पूर्णजनकतावच्छेदक धर्म विशिष्टाः शब्दाः सर्वासु विद्यासु वर्तन्ते। सर्वासु विद्यासु ते शब्दाः वर्तन्ते अस्मात् कारणात्
सर्वासु विद्यासु तत्प्रकाशते व्याकरणेन कथम साधुत्वम् आगच्छति कथम अयं शब्दः साधु कथम अयं शब्दः अस्यां विद्यायां समागतः तर्हि व्याकरणेन समागतः अतः सर्वासु विद्यासु तद्व्याकरणमेव प्रकाशते प्रकाशितं तद्व्याकरणमेव प्रकाशितं भवति तर्हि तम स्पष्टं भवति यत् अपवर्गस्य मोक्षस्य साधनं व्याकरणं वर्तते द्वारं व्याकरणं वर्तते साधनं व्याकरणं वर्तते वाङ्मलानां चिकित्सितम् अपनयन साधनं व्याकरणं वर्तते सर्वविद्यानां पवित्रम् अर्थात् साधुत्व प्रतिपादकत्वेन सर्वविद्यानां पवित्रं व्याकरणं वर्तते अथ च सर्वासु विद्यासु इदं व्याकरणमेव प्रकाशते यतो हि साधवः शब्दाः तत्र निहिताः भवन्ति साधुत्वं कथं केन प्रतिपादितं साधुत्वं व्याकरणेन प्रतिपादितम् अतः सप्तद्वारा व्याकरणस्य स्मरणं भवति अतः स्मृतं व्याकरणं तत्र प्रकाशितं भवति अतः सर्वासु विद्यासु व्याकरणं प्रकाशते अस्तु इदानीम् एतदेव स्यात् पुनः अग्रिमायां कक्षायां पुनः श्लोकम् अन्यत् श्लोकम् आदाय आगमिष्यामि अस्तु अद्य एतावदेव स्यात् नमो नमः सर्वेभ्यः धन्यवादः।